नमो नमः सर्वेभ्यः संस्कृत सुहृदेभ्यो रसिकेभ्यो नमस्कारः। मित्राणि, अद्यतनीय कक्षा प्रारंभा भवतु ततः पूर्वम् अहमेकं शुभाशुभं वदामि। आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः, नास्ति उद्यमशमो बन्धुः कृत्वा यं नावसीदति। इत्युक्ते आलस्यं यदस्ति अस्माकं शरीरे मनसि यः आलस्यः भवति, आलस्यं किमस्ति? शरीरस्थो महान् रिपुः, शरीरमध्ये स्थितः किमस्ति? महान् शत्रुः अस्ति, रिपुः अस्ति। नास्ति उद्यमशमो बन्धुः, उद्यम नाम परिश्रमं विहाय द्वितीयः कोऽपि मित्रं नास्ति। बन्धु नाम मित्रम्। अस्तु, बन्धुः अस्ति अस्माकं परिश्रमः एव, अस्माकं परिश्रममेव अस्माकं बन्धुः मित्रम् अस्ति। कृत्वा यं नावसीदति, इत्युक्ते यं कृत्वा परिश्रमं कृत्वा अवसीदति, दुःखमपि किं भवति? दूरी भवति। अतः अस्माभिः परिश्रमः करणीयः, आलस्यं न करणीयम्। सो अद्यतनीय कक्षा प्रारम्भं कुर्मः। पूर्वतने पाठे वयं किं किं पठितवन्तः इति स्मरन्ति वा भवन्तः? आम्, एकवारं तेषां पुनराभ्यासं कुर्मः। यथा तथा, यथा यथा अहं वदामि तथा भवन्तः कुर्वन्तु। सो यथा तथा, यथा राजा तथा प्रजा, यथा सचिन तेंदुलकरः क्रीडति तथा राहुल द्रविडः न क्रीडति। तस्य क्रीडनस्य शैली भिन्ना, एतस्य क्रीडनस्य शैली भिन्ना। सो यथा तथा, यथा अहं वदामि तथा भवान् करोतु, यथा तथा। सो एतद् अस्माभिः पठितम्। ततः गच्छति, गतवान्, गतवती। बालकः गच्छति, बालकः गतवान्, बालिका गतवती। त्रयाणाम् एकवारं वयम् अभ्यासं कुर्मः। आगच्छति कृपया स्पन्दनं टेक्स्ट्। अहम् इतः वदिष्यामि, भवान् अत्र भवति, अच्युतः नास्ति, भवान् अत्र भवति। अहं वदिष्यामि बालकः गच्छति, भवान् वदिष्यति बालकः गतवान्, भवान् वदिष्यति बालिका गतवती। स्त्रीलिङ्गे करणीयमस्ति। यत् एषः यत् वदिष्यति तस्य स्त्रीलिङ्गम्। अस्तु, यथा एषः वदिष्यति बालकः गतवान्, भवान् वदिष्यति बालिका गतवती। छात्रः पठितवान्, छात्रा पठितवती। अस्तु, छात्रः पठति, छात्रः पठितवान्, छात्रा पठितवती, छात्रा पठितवती। बालकः गच्छति, बालकः गतवान्, गतवान्, बालिका गतवती, बालिका गतवती। तो शिक्षकः पाठयति, शिक्षकः पाठयितवान्, पाठितवान्, शिक्षिकाः पाठितवती। तो सम्यक्। तर्हि एवं प्रकारेण वर्तमानकालः, तस्य भूतकाले पुल्लिङ्गः, पुनः स्त्रीलिङ्गं। गच्छति, गतवान्, गतवती। बालकः गतवान्, बालिका गतवती। पुरुषः कार्यं कृतवान्, महिला कार्यं कृतवती। तो राकेशः कार्यं कृतवान्, रमा कार्यं कृतवती। स्त्रीलिङ्गे कृतवती, पठितवती, लिखितवती। पुल्लिङ्गे कृतवान्, पठितवान्, हसितवान्, गतवान्, आगतवान्। एवं प्रकारेण अस्माभिः अभ्यासः कृतः। अहं 10 वादने शयनं करोमि, प्रातः 5 वादनपर्यन्तं शयनं करोमि। अहं 10 वादनतः प्रातः 5 वादनपर्यन्तं शयनं करोमि। तः पर्यन्तं, तः पर्यन्तम्। अहं प्रातः 10 वादनतः पादोन 11 वादनपर्यन्तं संस्कृत सम्भाषणं करोमि। प्रातः 10 वादनतः पादोन 11 वादनपर्यन्तं सम्भाषणं करोमि। तो तः पर्यन्तम्। अहं 12 वादनतः 12:30 वादनपर्यन्तं भोजनं करोमि। तः पर्यन्तम्। तो भवन्तः विस्मरन्ति चेत् वाक्यानि लिखन्तु। अहं सत्यं मध्ये मध्ये न वदामि।
तो अहम अद्य आरभ्य सत्यं वदिष्यामि। अहम अद्य आरभ्य संस्कृतेन वदिष्यामि। अद्य आरभ्य अहम सायंकाले व्यायामं करिष्यामि। अद्य आरभ्य, अद्य पर्यन्तं न करोमि, अद्य आरभ्य प्रारंभं करिष्यामि। अतः अद्य आरभ्य, श्वः आरभ्य, श्वः यत्किमपि कार्यं करणीयम् अस्ति ततः श्वः आरभ्य अहं निरन्तररूपेण संस्कृतेन वदिष्यामि। श्वः आरभ्य, तथैव परश्वः आरभ्य, अद्य आरभ्य, श्वः आरभ्य, परश्वः आरभ्य, तथैव प्रपरश्वः आरभ्य, अद्य आरभ्य, ह्यः आरभ्य, परह्यः आरभ्य, प्रपरह्यः आरभ्य। तो तर्हि एवं प्रकारेण अद्य, श्वः, परश्वः, प्रपरश्वः, अद्य, ह्यः, परह्यः, प्रपरह्यः तत्र आरभ्य इति योजितुं शक्यते। अस्तु, कुलभूषणः आगच्छति। कुलभूषणः आगच्छति। अस्तु, लेखनी, वर्णलेखनी, चन्दनशिखा, सुधाखण्डं च। अस्तु, कुलभूषणः अस्ति। अहं कुलभूषणस्य कृते लेखनीं ददामि। कस्य कृते? कुलभूषणः अस्ति, कुलभूषणस्य कृते लेखनीं ददामि। अहं कुलभूषणस्य कृते चन्दनशिखां ददामि। अहं कुलभूषणस्य कृते वर्णलेखनीं ददामि। अहं कुलभूषणस्य कृते सुधाखण्डं ददामि। भवान् मम कृते किं ददाति? भवतः कृते इति वदसि। सो अहं भवतः कृते लेखनीं ददामि। अहं भवतः कृते चन्दनशिखां ददामि। धन्यवादः। अहं भवतः कृते वर्णलेखनीं ददामि। अहं भवतः कृते सुधाखण्डं ददामि। सम्यक्, धन्यवादः। तो तर्हि भवतः कृते, मम कृते, मातुः कृते, पितुः कृते, कुलभूषणस्य कृते, बालकस्य कृते, तथैव स्त्रीलिङ्गे बालिकायाः कृते, कापि बालिका अस्ति तस्याः कृते, बालिकायाः कृते क्रीडनकं ददामि। छात्रायाः कृते लेखनीं ददामि। शिक्षिकायाः कृते सुधाखण्डं ददामि। तर्हि कस्याः कस्याः कृते? मातुः कृते, भगिन्याः कृते, देव्याः कृते। तथैव नपुंसकलिङ्गे अपि मन्दिरस्य कृते दानं ददामि। अहं भवनस्य कृते कार्यं करोमि। यस्य कृते, यस्याः कृते करोमि तत्र एतादृशवाक्यानां प्रयोगं वयं कर्तुं शक्नुमः। कृते, बालकस्य कृते। एकवारं स्पन्दनम् आगच्छति। पुरा एकः राजा आसीत्। पुरा एकः राजा आसीत्। कुलभूषणः अस्ति। कुलभूषणः एकवारं कर्ता। कुलभूषणस्य भवान् गृहं गतवान्। तस्य गृहे एतानि वस्तूनि आसन्। एते पशवः किमपि सर्वमस्ति। अत्र आसीत्, अत्र आसन्, पूर्वम् आसीत्। अस्तु, यथा कुलभूषणस्य गृहे शुनकः आसीत्, कुलभूषणस्य कृते गृहे दूरदर्शनम् आसीत्। अस्तु, कुलभूषणस्य गृहे किम् आसीत्? कुलभूषणस्य गृहे शुनकः आसीत्। उत्तमम्। कुलभूषणस्य गृहे दूरदर्शनम् आसीत्। कुलभूषणस्य गृहे कार्यानम् आसीत्। कुलभूषणस्य गृहे पूजागृहम् आसीत्। कुलभूषणस्य गृहे ग्रन्थालयः आसीत्। उत्तमं। कुलभूषणस्य गृहे आसीत् एकवचने। इदानीं रेक्स् आगच्छति। सः वदिष्यति स्पन्दनस्य गृहं सः प्रवासार्थं गतवान्। स्पन्दनस्य गृहे सः किं किं दृष्टवान्, सम्यक् कानि कानि वस्तूनि सः दृष्टवान्। यथा अत्र आगच्छति। यथा भवान् वदिष्यति स्पन्दनस्य गृहे सेवकाः आसन्। भवान् गतवान्, तत्र भूतकालस्य वार्ता। शुनकः आसीत्,
सेवकाः आसन् अस्तु तर्हि के आसन् तस्य गृहे एकवारं वदति वा स्पन्दनस्य गृहे सेवकाः आसन् स्पन्दनस्य गृहे धेनवः आसन् आम् स्पन्दनस्य गृहे ग्रन्थाः आसन् ओम् स्पन्दनस्य गृहे पात्राणि आसन् आम् स्पन्दनस्य गृहे यन्त्राणि आसन् उत्तमं यन्त्राणि आसन् तर्हि एवं प्रकारेण आसीत् आसन् सम्यक् शुनकः आसीत् सेवकाः आसन् दूरदर्शनम् आसीत् धेनवः आसन् कारयानम् आसीत् ग्रन्थाः आसन् पूजागृहम् आसीत् पात्राणि आसन् ग्रन्थालयः आसीत् यन्त्राणि आसन् सो एवं प्रकारेण भवन्तः तस्य प्रयोगं कर्तुं शक्नुवन्ति ततः अग्रे किम् आसीत् आसम् अहम् इदानीम् अत्र अस्मि सो प्रातः काले अहं छात्रावासे आसम् प्रातः काले 8 वादने अहं भोजनालये आसम् सो आसम् सो एकवारं स्पन्दनम् आगच्छति अहं वर्तमानकालिकं रूपं वदामि भवान् तस्य आसम् इति प्रयोगं परिवर्तनं करिष्यति सो अहं गायकः अस्मि अहं गायकः आसम् आसम् अहं बालकः अस्मि अहं बालकः आसम् अहं गृहे अस्मि अहं गृहे आसम् गृहे आसम् अहं छात्रः अस्मि अहं छात्रः आसम् अहम् आपणे अस्मि अहम् आपणे आसम् अहम् आपणे आसम् धन्यवादः तर्हि एवं प्रकारेण वर्तमानकाले अस्मि अहम् अत्र अस्मि अहं गृहे अस्मि अहं विद्यालये अस्मि अहं छात्रः अस्मि इदानीम् अस्मि अहम् इदानीं छात्रः तु नास्मि सम्यक् पूर्वे अहं छात्रः आसम् अहं बालकः आसम् एवं प्रकारेण भवन्तः तस्य प्रयोगं कर्तुं शक्नुवन्ति सो किमस्ति तालः अस्ति किमस्ति तालः अस्ति एकः तालः अस्ति एकः तालः एका कुञ्चिका एका कुञ्चिका एकः तालः एका कुञ्चिका एकं स्नानफेनकम् एकं स्नानफेनकम् एकः एका एकं सो एका संदंशिका एका संदंशिका एका योजनी एका योजनी एकः चषकः एकः चषकः एकं कंकतम् एकं कंकतम् एकः एका एकं सो किं किम् अस्ति एकः एका एकम् एकः बालकः एका बालिका एकं पुष्पम् एकः बालकः अस्ति एका बालिका अस्ति एकं पुष्पम् अस्ति तो एकः सुधाखण्डः एकं फलकम् एका शिक्षिका तो एकः एका एकं तो एकः दन्तकूर्चः अस्ति एकः दन्तकूर्चः अस्ति एकवारं सूत्रम् आगच्छति एकः एका एकम् वदति एकः दन्तकूर्चकः कूर्चः अस्ति एका अग्निपेटिका अस्ति एकं स्नानफेनकम् अस्ति उत्तमम् एकं स्नानफेनकम् अस्ति बहु धन्यवादः आगच्छति नेक्स्ट विवरणं किं किम् अस्ति एकः एका एकम् एकः चषकः अस्ति ओम एकः लेखनी अस्ति एकः एकं पत्रम् अस्ति उत्तमं ज्ञातवन्तः धन्यवादः एकः चषकः अस्ति एका लेखनी अस्ति एकं पत्रम् अस्ति भवन्तः अपि लिखन्तु
प्रयोगं कुर्वन्तु च। एकः एका एकम्, एकः बालकः अस्ति, एका छात्रा अस्ति, एकम् उपवनम् अस्ति। एकः एका एकम्, एकः एका एकम्। तो सुधाखण्डः अस्ति। किमस्ति? सुधाखण्डः अस्ति। लेखनं करोमि। तो अहं सुधाखण्डेन लिखामि। सुधाखण्डः अस्ति, सुधाखण्डेन लिखामि। अहं सुधाखण्डेन लिखामि। जलं पिबामि। अहं जलं पिबामि। चषकः अस्ति, अहं चषकेन जलं पिबामि। केन जलं पिबामि? चषकेन जलं पिबामि। चषकेन जलं पिबामि। अहं पत्रं लिखामि। अहं लेखनी अस्ति, लेखन्या पत्रं लिखामि। लेखनी लेखन्या पत्रं लिखामि। सो पुष्पम् अस्ति, जिघ्रामि। अहं नासिकया जिघ्रामि। अहं नासिकया पुष्पं जिघ्रामि। कया जिघ्रामि? नासिकया पुष्पं जिघ्रामि। सो अहं स्नानं करोमि। अहं स्नानफेनकेन स्नानं करोमि। केन करोमि? स्नानफेनकेन स्नानं करोमि। तो साधनं, साधनं यत्र भवति तत्र प्रयोगं कर्तुं शक्नुवन्ति। अस्तु, अहं जलेन स्नानं करोमि। अहं जलेन विना जीवितुं न शक्नोमि। अहं जलेन स्नानं करोमि। अहं हस्तेन भोजनं करोमि। अहं हस्तेन भोजनं करोमि। हस्तः हस्तेन, चषकः चषकेन। तो चषकेन जलं पिबति। सः चषकेन जलं पिबति। तो हस्तः हस्तेन। अग्निपेटिका अस्ति, अग्निशलाका अस्ति। तो दीपः अस्ति, अहम् अग्निशलाकया दीपं ज्वालयामि। अग्निशलाकया दीपं ज्वालयामि। तर्हि अग्निशलाका अग्निशलाकया, नासिका नासिकया। सो अहं वदामि, मुखेन वदामि। अहं मुखेन वदामि। अहं हस्तेन भोजनं खादामि। अहं हस्तेन पादकन्दुकं खेलामि। अहं पादेन पादकन्दुकं खेलामि। सो पादः पादेन, हस्तः हस्तेन, मुखं मुखेन, स्नानफेनकं स्नानफेनकेन, स्नानफेनकं स्नानफेनकेन। तथैव नासिका नासिकया। तो स्थालिका स्थालिकया। तो स्थालिका स्थालिकया। लेखनी लेखन्या। इदानीं तालः अस्ति, कुञ्चिका अस्ति। अहं कुञ्चिकया तालोद्घाटनं करोमि। कुञ्चिकया तालोद्घाटनं करोमि। कुञ्चिका कुञ्चिकया। तो तर्हि भवन्तः केन कया माध्यमेन भवन्तः किं किं कुर्वन्ति, कृपया तस्य अभ्यासं कुर्वन्तु। यथा अहं चमसेन पायसं खादामि। चमसः अस्ति, चमसेन पायसं खादामि। बालकः शिशुः अस्ति, शिशुः चमसेन दुग्धं पिबति। शिशुः चमसेन दुग्धं पिबति। तो वृद्धः चमसेन सूपं पिबति। वृद्धः चमसेन सूपं पिबति। स्पन्दनम् आगच्छति। भवान् केन किं किं करोति? अहं हस्तेन ओदनं खादामि। अहं हस्तेन ओदनं खादामि। इतोपि अङ्कन्या भवान् किं करोति? लेखन्या? अहं लेखन्याः पत्रं लिखामि। अहं भवतः कृते शब्दं ददामि, भवान् तस्य प्रयोगं। यथा चषकः चषकेन, हस्तः हस्तेन। अस्तु, चषकः चषकेन। अस्तु, हस्तः हस्तेन। पादः पादेन। पादेन। सुधाखण्डः
सुधाखंडेन अंगुली अंगुल्या अंगुली अंगुल्या नासिका नासिकया नासिकया स्थालिका स्थालिकया स्थालिकया तो स्नानफेनकं स्नानफेनकेन स्नानफेनकं स्नानफेनकेन जलं जलेन जलेन धन्यवादः तर्हि एवं प्रकारेण तस्य प्रयोगं भवन्तः कर्तुं शक्नुवन्ति अहं जलेन स्नानं करोमि सः चषकेन दुग्धं पिबति सो एवमेव भवन्तः प्रयोगं कर्तुं शक्नुवन्ति कुलभूषणः आगच्छति कृपया स्पन्दनमपि आगच्छति सरे आवयतु भवान् स्पन्दनम् आं तत्र भवति कृपया तत्र गच्छतु हाँ इदानीं स्पन्दनम् आगच्छति कुलभूषणः आगच्छति स्पन्दनं कुलभूषणेन सह आगच्छति स्पन्दनं कुलभूषणेन सह आगच्छति स्पन्दनं कुलभूषणेन सह गच्छति सार्धं गच्छति साथ में गच्छन्ति सो कुलभूषणेन सह गच्छति आम् पठन्ति वा आम् स्पन्दनं कुलभूषणेन सह पठति सार्धं पठन्ति सु सह उत्तमं धन्यवादः सह सो यथा पिता पुत्रेण सह आपणं गच्छति पिता केन सह गच्छति पिता पुत्रेण सह आपणं गच्छति अहं मित्रेण सह क्रीडामि अहं मित्रेण सह क्रीडामि सह सार्धं सार्धं कार्यं करणं यत्र भवति तत्र सह इति प्रयोगः अहं पित्रा सह मन्दिरं गच्छामि अहं पित्रा सह मन्दिरं गच्छामि अहं भोजनं खादामि भोजने ओदनमपि खादामि सूपमपि खादामि अहं ओदनेन सह सूपं खादामि अहं ओदनेन सह सूपं खादामि सह मित्रेण सह आपणं गच्छामि अहं संस्कृतेन सह हिन्दीम् अपि वदामि संस्कृतेन सह हिन्दीम् अपि वदामि सह सो तर्हि एवमेव भवन्तः प्रयोगं कर्तुं शक्नुवन्ति सह जलमस्ति यदि जलं नास्ति चेत् पुनः जीवनमस्ति वा नास्ति अतः जलेन विना जीवनं नास्ति जलमस्ति जलेन विना जीवनं नास्ति तो अहं शाकेन विना रोटिकां न खादामि सूपेन सह न खादामि अहं शाकेन विना रोटिकां न खादामि सो अहं अंकन्या विना चित्राकर्षणं न करोमि अंकनी आवश्यका लेखन्या अहं न करोमि सो एवं प्रकारेण विना जलेन विना अहं न जीवितुं शक्नोमि अहं मित्रेण विना आपणं न गच्छामि मित्रेण सह एव गच्छामि मित्रेण विना आपणं न गच्छामि अद्यत्वे जनाः दूरवाणी अस्ति दूरवाण्या विना तेषां जीवनं नास्ति भवन्तः दूरवाणी पश्यन्ति एव दूरवाणी आवश्यकी तो दूरवाण्या विना जीवनं नास्ति तो विना जलं जलेन विना हस्तः हस्तेन विना तो द्रोणी द्रोण्या विना तो एवं प्रकारेण विना इत्यस्य प्रयोगः मित्रं मित्रेण विना पिता पित्रा विना सो भ्रात्रा विना मात्रा विना एवं प्रयोगं कर्तुं शक्नुवन्ति तो आम् समाचारपत्रं यथा किमस्ति समाचारपत्रम् अस्ति तो समाचारपत्रमस्ति अद्य कः दिनाङ्कः 18 दिनाङ्कः अस्ति 18 दिनाङ्कस्य समाचारपत्रम् अद्यतन समाचारपत्रं किम् अद्यतन समाचारपत्रं शनिवासरः अस्ति अद्य कः वासरः शनिवासरः तो शनिवासरस्य समाचारपत्रम् अद्यतन समाचारपत्रम् अद्यतन कक्षा शनिवासरस्य कक्षा अद्यतन कक्षा तो तथैव ह्यस्तन यः कः वासरः आसीत्
ह्यः शुक्रवासरः, ह्यः कः वासरः? शुक्रवासरः। शुक्रवासरस्य कार्यक्रमः ह्यस्तन कार्यक्रमः। अद्य शनिवासरः, शनिवासरस्य कार्यक्रमः अद्यतन कार्यक्रमः। शुक्रवासरः ह्यः आसीत्, ह्यस्तन कार्यक्रमः, ह्यस्तन समाचारपत्रम्। सो अद्यतन समाचारपत्रम्। तथैव परह्यस्तन, ह्यः परह्य, परह्यस्तन। सो अद्यतन ह्यस्तन स्वस्तन। श्वः कः वासरः? श्वः रविवासरः। स्वस्तन, स्वस्तन कार्यक्रमः, स्वस्तन भोजनं, स्वस्तन कक्षा, स्वस्तन पाठः। तो यत् किमपि भविष्यति श्वः स्वस्तन, अद्य अद्यतन, अद्यतन पाठः, अद्यतन भोजनं। तो एक बार स्पन्दनम् आगच्छति। आम्, अद्य कः वासरः? अद्य शनिवासरः। शनिवासरः। शनिवासरस्य मध्याह्नभोजनम् अद्यतन मध्याह्नभोजनम्। भोजनम्। अस्तु, अद्यतन मध्याह्नभोजने भवान् किं किम् इच्छति? अद्यतन मध्याह्नभोजने अहं पनीर कीलाटम् इच्छामि। उत्तमम्। इतोपि मधुरं न इच्छति? न, मधुरं न सुखति। अस्तु, चिन्ता नास्ति। अद्यतन, अद्यतन कार्यक्रमे, अद्यतन पाठे, अद्यतन स्वाध्याये, अद्यतन यत्किमपि अस्ति, अद्यतन सम्पूर्ण दिनचर्यायाम् अद्यतन प्रातःकाले, अद्यतन प्रातःकालिक अल्पाहारे इड्ली आसीत्। तो अद्यतन मध्याह्नभोजने, अद्यतन सायंकाले, एवं प्रकारेण अद्यतन। तथैव श्वः कः वासरः? श्वः रविवासरः। रविवासरस्य दिनचरी स्वस्तन दिनचरी। तर्हि श्वः इति न वदामश्चेत् स्वस्तन कार्यक्रमे, स्वस्तन अल्पाहारे, स्वस्तन मध्याह्नभोजने, स्वस्तन पाठे, स्वस्तन पाठे वयं संस्कृत संभाषणस्य अन्य बिन्दून् पठिष्यामः। एवं प्रकारेण स्वस्तन। तथैव ह्यस्तन। अस्तु, एकवारं रेक्स् आगच्छति कृपया। आम् जी, अस्माकं देशस्य प्रधानमन्त्रिणः नाम किम्? मम देशस्य प्रधानमन्त्री नाम नरेन्द्र मोदी। हाँ, श्रीमान नरेंद्र दामोदर दास मोदी अस्ति। तर्हि नरेंद्र दामोदर दास मोदी इदानीन्तन प्रधानमन्त्री, इदानीन्तन प्रधानमन्त्री। ततः पूर्वं प्रधानमन्त्री कः आसीत्? डॉक्टर मनमोहन सिंह आसीत्। सम्यक्। तर्हि पूर्वतन प्रधानमन्त्री डॉक्टर मनमोहन सिंह आसीत्। इदानीन्तन प्रधानमन्त्री नरेंद्र दामोदर दास मोदी अस्ति। तो पूर्वतन, इदानीन्तन। तो पूर्वतन रक्षा मंत्री निर्मला सीतारमण आसीत्। इदानीन्तन रक्षा मंत्री कः अस्ति? राजनाथ सिंह अस्ति। पूर्वतन, इदानीन्तन। तो पूर्वतन संभाषण कक्षा सामूहिकी भवति स्म, इदानीन्तन कक्षा ऑनलाइन भवति। सो इदानीन्तन, पूर्वतन, इदानीन्तन, अद्यतन, स्वस्तन, ह्यस्तन, पूर्वतन, इदानीन्तन। इदानीन्तन प्रधानमन्त्री, इदानीन्तन उत्तराखण्डस्य मुख्यमन्त्री त्रिवेन्द्र सिंह रावत महोदयः अस्ति। इदानीन्तन। पूर्वतन मुख्यमंत्री कः आसीत्? पूर्वतन मुख्यमंत्री श्रीमान हरीश रावत महोदयः आसीत्। पूर्वतन, इदानीन्तन। तो ज्ञातवन्तः? तर्हि पूर्वतन, इदानीन्तन। इदानीम् अहम् अत्र अस्मि। इदानीम् अहम् अत्र अस्मि। गतदिवसे सायंकाले अहं क्रीडाक्षेत्रे आसम्। गतदिवसे सायंकाले अहं क्रीडाक्षेत्रे आसम्। गतदिवसे, गतसप्ताहे अहं प्रातःकाले छात्रावासे आसम्। गतसप्ताहे, सो गतदिवसे, गतसप्ताहे, गतवर्षे अहं सोमेश्वरे आसम्। गतवर्षे अहं सोमेश्वरे आसम्। गतवर्षे, गतसप्ताहे, गतदिवसे, सो गतहोरायाम् अहं
छात्रावासे आसम् गत वर्षे गत दिवसे गत मासे गत वर्षे एवं प्रकारेण भवन्तः प्रयोगं कर्तुं शक्नुवन्ति। गत मासे स्पन्दनम् आगच्छति कृपया। गत कुत्र आसीत् भवान्? गत वर्षे भवान् कुत्र आसीत् अस्मिन् समये? गत वर्षे अहं गृहे आसम्। गत सप्ताहे भवान् सायंकाले कुत्र आसीत्? गत वर्षे सायंकाले अहं क्रीडाक्षेत्रे आसम्। सम्यक्, धन्यवादः। तर्हि गतवर्षे, गतमासे, गतसप्ताहे, गतहोरायां यत्किमपि अस्ति तत्र आसम्। मम मित्रं गतसप्ताहे अत्रैव आसीत्। एवं प्रकारेण भवन्तः अपि गत इत्यस्य प्रयोगं कर्तुं शक्नुवन्ति। इदानीम् अद्य अहम् अत्रैव अस्मि। आगामी दिने अहं कार्यालये भविष्यामि। आगामी सप्ताहे, आगामी वर्षे अहम् इतोपि सम्यक् संस्कृतं वदिष्यामि। आगामी सप्ताहे अहं नूतन पाठं पठिष्यामि। इदानीं आगामी, इदानीं गत सप्ताहे, गत वर्षे, गत क्षणे, गत होरायां, तथैव आगामी वर्षे, आगामी सप्ताहे। एवं प्रकारेण भवन्तः प्रयोगं कर्तुं शक्नुवन्ति। आगामी अंधकारः भवति दीपं ज्वालयामि। यदा अंधकारः भवति तदा अहं दीपं ज्वालयामि। यदा अंधकारः भवति तदा अहं दीपं ज्वालयामि। यदा कालांशः भवति तदा अहं संस्कृतं पाठयामि। यदा कालांशः भवति तदा अहं संस्कृतं पाठयामि। एकवारं स्पन्दनम् आगच्छति। आम्, यदा तदा, कृपया पश्यन्तु। अहं वाक्यं वदामि, भवान् यदा तदा इति योजयतु। परीक्षा भवति सः पठति। यदा परीक्षा भवति तदा सः पठति। बुभुक्षा भवति भोजनं करोमि। यदा बुभुक्षा अस्ति तदा भोजनं करोमि। वृष्टिः भवति छत्रं स्वीकरोमि। यदा वृष्टिः भवति तदा छत्रं स्वीकरोमि। ज्ञातवन्तः? धन्यवादः। यदा तदा, यदा परीक्षा सन्निकटा भवति तदा अहम् अधिकं पाठं पठामि। यदा तदा, यदा भवान् मम गृहम् आगमिष्यति तदा अहं भवतः स्वागतं करिष्यामि। यदा तदा, यदा भवान् संस्कृतं वदिष्यति तदा आनन्दम् अनुभविष्यति। यदा तदा, यदा यदा हि धर्मस्य ग्लानिः भवति भारत अभ्युत्थानम् अधर्मस्य तदा आत्मानं सृजाम्यहम्। यदा तदा, यदा भवन्तः सम्यक् पाठं पठिष्यन्ति तदा ज्ञानम् अर्जिष्यन्ति। यदा तदा, यदा भवान् समयेन कार्यं करिष्यति तदा निश्चयेन सफलः भविष्यति। यदा तदा, एवं प्रकारेण भवन्तः अपि वाक्यप्रयोगं कुर्वन्तु। यदा तदा। अग्रे चलामः, तदा किञ्चित् अग्रे। इदानीम् अहं कार्यं करोमि। इदानीम् अहं संस्कृतं पाठयामि। पूर्वम् अहं संस्कृतं पठामि स्म। इदानीं पठामि, पूर्वं पठामि स्म। बाल्यकाले अहं बहु चञ्चलतां करोमि स्म। एकवचने नास्ति,
एका एव क्रिया यदा बारं बारं क्रियते तदा करोमि स्म, पठामि स्म, हसामि स्म। तो यदा अहं शास्त्री कक्षायां पठामि स्म तदा अहं ऋषिकेशे वसामि स्म, ऋषिकेशे वसामि स्म, पठामि स्म। मम मित्रं गतवर्षपर्यन्तं ऋषिकेशे वसति स्म, ऋषिकेशे वसति स्म। अवसत् एकवारम् अवसत्, परन्तु वसति स्म इत्युक्ते बारं बारं सा एव क्रिया करोति स्म। अतः पठति स्म, लिखति स्म, हसति स्म, अहं करोमि स्म। अहं गतसप्ताहपर्यन्तं लेखनाभ्यासं करोमि स्म, इदानीं न करोमि, गतसप्ताहपर्यन्तम् अहं लेखनाभ्यासं करोमि स्म। एवं प्रकारेण भवन्तः अपि वाक्यप्रयोगं कर्तुं शक्नुवन्ति। सो करोति करोति स्म, पठति पठति स्म। वर्तमानकालिक्रियाया सह स्म इति प्रयोगेन भूतकालिक प्रयोगः भवितुम् अर्हति। सो यथा करोति करोति स्म, पठति पठति स्म। बालकः पाठं पठति स्म, अपठत् एकवारम् अपठत्, पठति स्म बारं बारं सा एव क्रिया करोति स्म। सो एकवारं स्पन्दनम् आगच्छति, पठति पठति स्म। भवान् किं किं करोति स्म पूर्वम्? अहं पूर्वं पाठयामि स्म। अहं गतवर्षे क्रीडामि स्म। का क्रीडा? अहं हस्तकन्दुकं क्रीडामि स्म, क्रीडति स्म। इदानीं हस्तकन्दुकं न क्रीडति, अपरां क्रीडां क्रीडति, अतः वदति हस्तकन्दुकं क्रीडामि स्म। धन्यवादः। तर्हि एका एव क्रिया यदा बारं बारं क्रियते स्म तदा भूतकालिक्रियया सह स्म इत्यस्य प्रयोगं वयं कर्तुं शक्नुमः। सो तथैव भवन्तः प्रयोगं कर्तुं शक्नुवन्ति। अहं भोजनालयं गच्छामि, भोजनं करोमि। अहं भोजनालयं गच्छामि, भोजनं करोमि। अहं भोजनालयं गत्वा भोजनं करोमि। भोजनालयं गच्छामि, भोजनं करोमि। भोजनालयं गत्वा भोजनं करोमि। अहं विद्यालयं गच्छामि, पाठं पठामि। अहं विद्यालयं गत्वा पाठं पठामि। अस्तु, अहं पाठं पठामि, गृहम् आगच्छामि। अहं पाठं पठित्वा गृहम् आगच्छामि। त्वा पठित्वा, लिखित्वा, हसित्वा, नीत्वा। सो एवं प्रकारेण एकवारम् अभ्यासं कुर्मः। आगच्छति स्पन्दनं कृपया। अहं क्रियापदं वदामि, स्पन्दनं तेषां क्रियापदानां त्वा इति प्रयोगं करिष्यति। यथा गच्छति, गत्वा। सो गच्छति, गत्वा। पठति, पठित्वा। लिखति, लिखित्वा। क्रीडति, क्रीडित्वा। सो नयति, नीत्वा। उत्तमं। खादति, खादित्वा। करोति, कृत्वा। कृत्वा। शृणोति, श्रुत्वा। श्रुत्वा। जानाति, ज्ञात्वा। ददाति, दत्त्वा। दत्त्वा। स्मरति, स्मृत्वा। सूचयति, सूचयित्वा। सूचयित्वा। स्थापयति, स्थापयित्वा। रोदिति, रोदित्वा। रुदित्वा। धन्यवादः। तर्हि रुदिति, रुदित्वा। किं किं कृत्वा भवन्तः किं किं कुर्वन्ति? तो पाठं पठित्वा गृहम् आगच्छामि। अहं विद्यालयं गत्वा विद्याभ्यासं करोमि। अहं भोजनालयं गत्वा भोजनं खादामि। सो अहं आपणं गत्वा वस्तून् आनयामि। सो एवं प्रकारेण अहं संस्कृतसम्भाषणकक्षां गत्वा संस्कृतं पठामि, संस्कृतं वदामि। अहं गृहे भूत्वा संस्कृतं पठामि। एवं प्रकारेण भवन्तः त्वा पठित्वा, लिखित्वा, हसित्वा। अहं हसित्वा आनन्दम् अनुभवामि। अहं व्यायामं कृत्वा स्वस्थः
भवामि। अस्तु एवं प्रकारेण भवन्तः तेषां प्रयोगं कर्तुं शक्नुवन्ति। अस्तु तर्हि अद्यतनबिन्दवः अत्रैव समाप्यन्ते। एकां हास्यकणिकां श्रावयित्वा अद्यतनपाठं विरमामः। अस्तु एकदा एकः गृहस्थः इत्युक्ते दम्पतिः, माता पिता तेषां पुत्रः च भ्रमणार्थं नदीतीरं गतवन्तः। तो त्रयः अपि गतवन्तः। किञ्चित् कालात् परं पुत्रस्य मुखे किमासीत्? चाकलेयः आसीत्। चाकलेयः खादन् खादन् तस्य चाकलेयः जले पतितः। सः रुदन् प्रारम्भः, मम चाकलेयः जले पतितः, मम चाकलेयः जले पतितः इति उक्त्वा सः रोदनं कुर्वन् प्रारम्भः अभवत्। तो तस्य पिताजी वदति, चिन्ता मास्तु पुत्र, एतत् जलम् अस्माकं साक्षात् गृहे नलिकातः आगच्छति, भवतः चाकलेयः ततः एव गृहमागमिष्यति, चिन्ता नास्ति। अस्तु। पुत्रः कथञ्चित् इदानीं रोदनं कृतवान्, स्थगितवान्। किञ्चित् कालात् परं तस्य माता इत्युक्ते किम् अभवत्? जले निमग्ना अभवत्। सः इदानीं किं कृतवान्? रोदनं कृतवान्। पिताजी एव रोदनं कृतवान्। अस्तु। पुत्रः इदानीं वदति, पिताजी चिन्ता मास्तु, जलम् अस्माकं गृहे आगच्छति किल नलिकातः, माताजी ततः एव आगमिष्यति। एवं प्रकारेण हास्यकणिकानां प्रयोगं वयं संस्कृतमाध्यमेन कर्तुं शक्नुमः। अद्यतनपाठः अत्रैव समाप्यते। श्वः पुनः भवद्भिः मिल्यते। नमो नमः।